राज भीमाय नमो ग्रेवदाय च दूरे वदाय च नमो हन्त्रे जानीयसे च नमो वृक्षेभ्यो ऋगेशेभ्यो नमस्काराय नमः संभवाय च मयो भवाय नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः भार्याय च भार्याय च नमः वदनाय च उत्तरणाय च नमः तीर्थयाय च गोल्याय च नमः कौशिलाय च जयनाय च नमः कपर्दिने च पुलस्ताय च नमः हिरण्याय च पृथ्व्याय च नमो वज्राय च घोषाय च नमस्तल्याय च गह्याय च नमो पाठ्याय च कपरेशाय च नमः सूर्याय च अर्ध्याय च नमः भागुसव्याय च रस्याय च नमो लोभ्याय च लोभ्याय च नमः उर्वजाय च सुरजाय च नमः कर्णाय च पर्णसदाय च नमः गुरुमाणाय च विघ्नते च नमः अखिलते च प्रखिलते च नमः युगभ्यो नमो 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 महाग्निकेभ्यो देवानागुणेभ्यो नमो विजयकेभ्यो नमो विजयकेभ्यो नमः निगेभ्यो अंतसतपदे दरिद्रनीललोहिलाय साम्रजानामे कामशो नाम भैरवारोगमोदिनः दिव्यनाम मार्दनाय तपसे कपदिने जयदीनाय बबलामहे मतिः जनासवसति वरे चतुर्पदे विश्वां पुरुषां ग्रामे अस्मिन् नातु धम्मा जाते रुद्रशिवातनोः